त्रिस्तिरस्त्रिप्रलम्बश्च त्रिसमस्त्रिषु चोन्नतः त्रिताम्रस्त्रिषु च स्निग्धो गम्भीरस्त्रिषु नित्यशः त्रिवलिमांस्त्रयवनतश्चतुर्व्यङ्ग्यस्त्रिशीर्षवान् चतुष्कलश्चतुर्लेखश्चतुष्किष्कुश्चतुस्समः चतुर्दशसमद्वन्द्वश्चतुर्दंष्ट्रश्चतुर्गतिः महोष्टहनुनासश्च पञ्चस्निग्धोऽष्टवंशवान् दशपद्मो दशबृहत् त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनुस्त्रिभिर्व्याप्नोति राघवः सत्यधर्मपरः श्रीमान् सङ्ग्रहानुग्रहे रतः देशकालविभागज्ञः सर्वलोकप्रियं वदः भ्राता च तस्य द्वैमात्रा सौमित्रिरपराजितः अनुरागेण रूपेण गुणैश्चैव तथाविधः तावुभौ नरशार्दूलौ त्वद्दर्शनसमुत्सुकौ विचिन्वन्तौ महीं कृत्स्नमस्माभिरभिसङ्गतौ त्वामेव मार्गमाणौ तौ विचरन्तौ वसुन्धरां ददर्शतु मृगपतिं पूर्वजेनावरोपितम् ऋष्यमुखस्य पृष्ठे तु बहुपादपसङ्कुले भ्रातुर्भयार्तमासीनं सुग्रीवं प्रियदर्शनं वयं तु हरिराजं तं सुग्रीवं सत्यसङ्गरं परिचार्यास्महे राज्यात् पूर्वजेनावरोपितं ततस्तौ चिरवसनौ धनुप्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यं देशमुपागतौ ततो दृष्ट्वा नरव्याघ्रौ धन्विनौ वानरर्षभः अभिप्लुतो गिरेस्तस्य शिखरं भयमोहितः ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः तयोः समीपं मामेव प्रेषयामास सत्वरं तावहं पुरुषव्याघ्रौ सुग्रीववचनात् प्रभु रूपलक्षणसम्पन्नौ कृताञ्जलिरुपस्थितः तौ परिज्ञाततत्त्वार्थौ मया प्रीतिसमन्वितौ पृष्ठमारोप्य तं देशं प्रापितौ पुरुषर्षभौ निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तयोरन्योन्यसंलापाद् भृशं प्रीतिरजायत तत्रस्थौ प्रीतिसम्पन्नौ हरीश्वर नरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया तं ततः सान्त्वयामास सुग्रीवं लक्ष्मणाग्रजः श्रीहेतोर्वालिना भ्रात्रा निरस्तमुरुतेजसा ततस्त्वन्नाशजं शोकं रामस्याक्लिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय न्यवेदयत् तच्छ्रुत्वा वानरेन्द्रस्तु लक्ष्मणेनेरितं वचः तदासी निष्प्रभोत्यर्थं ग्रहग्रस्त इवांशुमान् ततस्त्वद्गात्रशोभिनी रक्षसा क्रियमाणया यान्याभरणजालानि पातितानि महीतले तानि सर्वाणि रामाय आनीय हरियूतपाः तं दृष्ट्वा दर्शयामासु गतिं तु न विदुस्तव तानि रामाय दत्तानि मयैवोपहृतानि च स्वनवन्त्यवकीर्णानि तस्मिन् विगतचेतसि तान्यङ्के दर्शनीयानि कृत्वा बहुविधं तव तेन देवप्रकाशेन देवेन परिदेवितम् पश्यतस्तानि रुदतस्तां यतश्च पुनः पुनः प्रादीपयन् दाशरथेस्तानि शोकहुताशनं शहितं च चिरं तेन दुःखार्तेन महात्मना मयापि विविधैर्वाक्यैः पृच्छ्रादुत्थापितः पुनः तानि दृष्ट्वा महार्हाणि दर्शयित्वा मुहुर्मुहुः राघवः सह सौमित्री सुग्रीवं संन्यवेशयत् तवा दर्शनादार्ये राघवः परितप्यते महता ज्वलता नित्यम् अग्निनेवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकश्चिन्ता च राघवं तापयन्ति महात्मानम् अग्न्यगारम् इवाग्नयः तवा दर्शनशोकेन राघवः प्रविचाल्यते महता भूमिकम्पेन महानिव शिलोच्छयः काननानि सुरम्याणि नदीः प्रस्रवणानि च चरन्न रतिमाप्नोति त्वामपश्यन् नृपात्मजे
स त्वामनुजः शार्दूलः क्षिप्रं प्राप्स्यति राघवः समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितौ रामसुग्रीवावुभाव कुरुतां तदा समयं वालिनं हन्तुं तव चान्वेषणं प्रति तदस्ताभ्यां कुमाराभ्यां वीराभ्यां स हरीश्वरः किष्किन्धां समुपागम्य वाली युधि निपातितः ततो निहत्य तरसा रामो वालिनमाहवे सर्वक्ष हरिसङ्घानां सुग्रीवमकरोत्पत्तिं रामसुग्रीवयोरैक्यं देव्येवं समजायत हनुमन्तं च मां विद्धि तयोर्दूतमिहागतम् स्वराज्यं प्राप्य सुग्रीव समानीय हरीश्वरान् त्वदर्थं प्रेषयामास दिशो दश महाबलान् आदिष्टा वानरेन्द्रेण हरयश्च महौजसा आद्रिराजप्रतीकाशा सर्वतः प्रस्थिता महीम ततस्तु मार्गमानास्ते सुग्रीववचनानुगाः चरन्ति वसुधां कृत्स्नं वयमन्ये च वानराः अङ्गदो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलस्त्रिभागबलसंवृतः तेषां नो विप्रनष्टानां विन्ध्ये पर्वतसत्तमे वृषं शोकपरीतानाम् अहोरात्रगणो गताः ते वयं कार्यनैराश्यात् कालस्यातिक्रमेण च भयाच्च कविराजस्य प्राणां त्यक्तुं व्यवस्थितः विचित्य वनदुर्गाणि गिरिप्रस्रवणानि च अनासाद्य पदं देव्याः प्राणां त्यक्तुं व्यवस्थिताः ततस्तस्य गिरेर्मूर्ध्नि वयं प्रायमुपास्महे दृष्ट्वा प्रायोपविष्टांश्च सर्वान् वानरपुङ्गवान् वृषं शोकार्णवे मग्नः पर्यदेव यदङ्गदः तव नाशं च वैदेहि वालिनश्च तथा वधं प्रायोपवेशमस्माकं मरणं च जटायुषः तेषां न स्वामि सन्देशान् निराशान् मुमूर्षताम् कार्यहेतोरिवायातः शकुनिर्वीर्यवान् महान् गृध्रराजस्य सोदर्या सम्पातिर्नाम गृध्रराट् श्रुत्वा भ्रातृवधं कोपातिदं वचनमब्रवीत् यवीयानकेन मे भ्राता अतः क्व च निपातितः एतदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः अङ्गदो अकथयत तस्य जनस्थाने महद्वदं रक्षसा भीमरूपेण त्वामुद्दिश्य यथायथम् जटायुषो वदं श्रुत्वा दुःखितः सोरुणात्मजः त्वां शशंस वरारोहे वसन्तीं रावणालये तस्य तद्वचनं श्रुत्वा सम्पाते प्रीतिवर्धनम् अङ्गदप्रमुखा सर्वे ततः सम्प्रस्थिता वयं विन्ध्यात् उत्थाय सम्प्राप्ताः सागरस्यान्तम् उत्तरं त्वद्दर्शनकृतोत्साहा हृष्टास्तुष्टा प्लवङ्गमाः अङ्गदप्रमुखा सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मुहुः पुनर्भीतास्त्वद्दर्शनसमुत्सुकाः अताहं हरिसैन्यस्य सागरं प्रेक्ष्यसीदतः व्यवधूय भयं तीव्रं योजनानां शतं प्लुतः लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टस्त्वं च शोकनिपीडिता एतत्ते सर्वमाख्यातं यथा वृत्तमनिन्दिते अभिभाषस्त्व मां देवि दूतो दाशरथेरहं तं मां रामकृतोद्योगं त्वन्निमित्तं निहागतं सुग्रीव सचिवं देवि बुद्ध्यस्व पवनात्मजं कुशली तव काकुत्स्था सर्वशस्त्रभृताम्बरः गुरोराराधने युक्तो लक्ष्मणः शुभलक्षणः तस्य वीर्यवतो देवि भर्तुस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह मयेयम् असहायेन चरता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गविजयैषिणा दिष्ट्याहं हरिसैन्यानां त्वन्नाशमनुशोचताम् अपनेष्यामि सन्तापं तवारेगमशंसनात् दिष्ट्या हि मम न व्यर्थं देवि सागरलङ्घनं प्राप्स्याम्यहमिदं दिष्ट्या तद्दर्शनकृतं यशः राघवश्च महावीर्यः क्षिप्रं त्वाम् अभिवत्स्यते समित्रबान्धवं हत्वा रावणं राक्षसाधिपं माल्यवान्नाम वैदेही गिरीणाम्
तमो गिरिः ततो अभ्यगच्छत् गोकर्णं पर्वतं केसरी हरिः स च देवर्षिभिर्दिष्टः पिता मम महाकविः तीर्थे नदीपते पुण्ये शम्बसादनमुद्धरत् तस्याहं हरिणक्षेत्रे जातो वातेन मैथिली हनुमानिति विख्यातो लोके स्वेनैव कर्मणा विश्वासार्थं तु वैदेही भर्तुरुक्ता मया गुणाः अचिराद् राघवो देवी स्वामितो नयिता नघे एवं विश्वासिता सीता हेतुभिः शोककर्षिता उपपन्नैरभिज्ञानैर्दूतं तम् अवगच्छति अतुलं जगता हर्षं प्रहर्षेण च जानकी नेत्राभ्यां वक्रपक्ष्मभ्यां उमोजानन्दजं जलम् चारु तद्वदनं तस्यास्ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष राहुमुक्त इवोडुराट् हनुमन्तं कविं व्यक्तं मन्यते नान्यथेति सा ततोवाच हनुमांस्तामुत्तरं प्रियदर्शनाम् एतत्ते सर्वमाख्यातं समाश्वसिः मैथिली किं करोमि कथं वा ते रोचते प्रतियाम्यहम् अते सुरे संयति शम्बसादने कपिप्रवीरेण महर्षिचोदनात् ततोऽस्मि वायुप्रभवो हि मैथिलीप्रभावतस्तत् प्रतिमश्च वानरः इति श्रीमद् रामायणे सुन्दरकाण्डे 35 सर्गः।